तृतीयः पाठः वार्तालापः लट् ड्रिट् लकारयोः पुनरावृत्तिः। संस्कृत में काल को लकार कहते हैं एवं क्रिया के मूल रूप को धातु कहते हैं। धातु के इन्हीं मूल रूपों का प्रयोग हम लकारों में करते हैं। संस्कृत में पढ़ाए जाने वाले लकार हैं लट् लकार वर्तमान काल, लृट् लकार भविष्यत काल, लंग लकार भूतकाल, लोट लकार आज्ञा आदेश, विधि लिंग लकार चाहिए के योग में। लट् लकार का प्रयोग वर्तमान काल के लिए किया जाता है तथा लृट् लकार का प्रयोग भविष्यत काल के लिए किया जाता है। निम्नलिखित उदाहरणों को देखिए। लट् लकारः वर्तमान काल, सः पठति। लृट् लकारः भविष्यत काल, सः पठिष्यति। तौ पठतः, तौ पठिष्यतः। ते पठन्ति, ते पठिष्यन्ति। त्वं खादसि, त्वं खादिष्यसि। युवां खादथः, युवां खादिष्यथः। यूयं खादथ, यूयं खादिष्यथ। अहं क्रीडामि, अहं क्रीडिष्यामि। आवां क्रीडावः, आवां क्रीडिष्यावः। वयं क्रीडामः, वयं क्रीडिष्यामः। सारिके त्वं कुत्र गच्छसि? अनिके अहं स्वमातुल्यस्य गृहं गच्छामि। तव मातुल्यस्य गृहं कुत्र अस्ति? मम मातुल्यस्य गृहं यमुनानगरे अस्ति। यमुनानगरे एव मम पितामहस्य गृहम् अस्ति। तत्र अम्बा नामना चित्रकारम् अस्ति। तस्य पृष्ठतः एव मम मातुल्यस्य गृहम् अस्ति। तत्र एव मम पितामहस्य गृहम् अपि अस्ति। अहम् अपि यदा कदा तत्र गच्छामि। अहम् अधुना एव गच्छामि। किम् तत्र किमपि प्रयोजनम् अस्ति? आम्, अद् राहुलस्य जन्मदिवसम् अस्ति। तत्र उत्सवस्य आयोजनं भवति। त्वमपि मया सह चल। न न, अहम् विद्यालयस्य पुस्तकालयं पुस्तकानि आनेतुं गच्छामि। परम् अधत्वे अवकाशः सन्ति। त्वं किमर्थं विद्यालयं गमिष्यसि? अस्माकम् अवकाशः सन्ति। परं विद्यालयस्य कार्यालये पुस्तकालये च कार्याणि भवन्ति। अद् तु अहं मातुल्यस्य गृहं गच्छामि। श्वः अहमपि चलिष्यामि। सारिके श्वः अहम् अपि त्वया सह गमिष्यामि। परम् अद्य तु अहं पुस्तकालयं प्रति गच्छामि एव। भवतु, त्वं गच्छ, अहम् अपि चलिष्यामि। अन्यथा माता क्रोत्स्यति। श्वः मेलिष्यावः, तदा पुस्तकालयं गमिष्यावः। शब्दार्थाः, शब्दों के अर्थ। मातुलः, मामा। चित्रागारम्, सिनेमा हॉल। प्रयोजनम्, काम। आयोजनम्, आयोजन। आनेतुम्, लाने के लिए। क्रोध्यति, वह क्रोध करेगी। नये अव्यय, पृष्ठतः, पीछे। यदा कदा, जब कभी। अधुना, अब। किमपि, कुछ भी। सह, साथ। अद्यत्वे, आजकल। किमर्थम्, किस लिए। श्वः, कल, आने वाला। प्रति, की ओर। अन्यथा, नहीं तो। तदा, तब। नई धातुएं, क्रुद्ध, क्रोध करना। आ, जमा, गम, आना।